सन्तति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितः चलादाचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वरभृतः श्रीवस्वच्छाया घटितकपटस्प्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरे शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे वृषं तन्वी मध्ये पृथुरुरसिजारो विषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्ककस्तूरी रजनिकरबिम्बं जलमयम् कलाभिः कर्पूरे मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुराराधेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकरणानामसुलभा तदा ह्येते नीतशतमखमुखा सिद्धिमतुला तव द्वारोपान्तस्थितिभिरणिमाध्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरे पत्नीं पद्मां हरसहचरीमद्रितनया तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कदय कलितालक्तकरसम् पिबेयं विद्यार्थी तव चरणनिर्नेजनजलम् प्रकृत्या मूकानामपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसता सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपासव्यतिकरः परानन्दाभिक्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरणे
सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौविध्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तुते। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणि नमोऽस्तुते। అందరికీ నమస్కారం. ఆ తల్లి అనుగ్రహం వల్ల, అమ్మ కృప వల్ల మేము 100 సౌందర్యలహరి శ్లోకాలు పూర్తి చేయగలిగాము. అందరికీ ఆ తల్లి ఆశీస్సులు ఉండాలని కోరుకుంటున్నాను. అందరికీ నమస్కారం. ఆ అమ్మవారి దయ వల్ల సౌందర్యలహరి శ్లోకాలు 100 శ్లోకాలు పూర్తి చేసినందుకు చాలా ఆనందంగా ఉంది. పాడిన మాకు, విన్న మీ అందరికీ అమ్మవారి ఆశీస్సులు ఎల్లప్పటికీ ఉండాలని ఆశిస్తున్నాను.